अथ श्री राम रक्षा स्त्रोत्र ओम श्री राम रक्षा स्त्रोत्र मंत्र बुध कौशिक ऋषि श्री सीता रामचंद्रो देवता अनुष्टुभ छंद सीता शक्ति श्रीमान हनुमान श्री रामचंद्र प्रीत्यर्थे राम रक्षा जपे विनियोगः अथ ध्यानम ध्यादाजा धृतशरधनु संबद्ध पद्मास्थत वाचोवसानम नवकमलतलस्पर्धि नेत्र प्रसन्न वामाङ्कारूढशीता नीरदाभम् नानालङ्कारदीप्तं नानालङ्कारदीपं दधतमुरुजटा मण्डलं अथ स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकीलक्ष्मणोपेतं जटामुकुटुमण्डितम् सासितूणधनुर्बाणो पाणिं नक्कञ्चरान्तकम् श्वलीलया जगत्त्रातुर् आविरभूतमजम् विभुं राम रक्षाम पठेत् ताज्ञो पापघनीं सर्वकामदम् शिरो मे राघव हपातु भालं दशरथात्मजः कौसल्ये योगशौपातु विश्वामित्रप्रिय श्रुतिः ग्राणम् पातु मखताता मुखम् सोमित्वत्सलम् जिहुवाम् विद्यानिधि पातु कंठम् भरतवन दितः स्कंधो दिव्यायुधापातु भुजावु भगनेश कार्मकः करोषीतापति पातु, पातु रिदयम् जाम दग्नजितः मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवे सह पातु शक्थिनी हनुमत्प्रभुः उरू रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृतपातु जङ्घे दशमुखान्तकः पाद विभीषणश्रीद पाखिल वुताम बलोपेता रक्षा युकती पठे सचिरायु सुखी पुत्री विजयी विनयी भाताल भूतल चारिण सदम सदमचारिण न द्रष्टुमपि सक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्देति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिम् मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनाम्ना विरक्षितम् यह कंठे धारये तस्य करस्थाः सर्वशुद्धयः वज्रपञ्जरनामेदम यो रामकवचम् स्मरे अभ्याहताज्ञः सर्वत्र लभते जयमङ्गलं आदिष्टवान यथा स्वप्ने राम रक्षामि मां हरहो तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान्सनः प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापशौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ ताये तां नो रघूत्तमौ आत्तसज्जधनुषा विशुस्पृशावक्षया शुगनिषङ्गशङ्गिनौ रक्षणाय मम लक्ष्मणा वक्रतः पथिषदेव गच्छताम् सन्नद्धः कवची खड्गी चाप बान धरो युवा गच्छन्मनोरथान्नः स रामः पातु लक्ष्मणः रामो दासरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभ सीमा प्रमेयराक्रमेता जप नि मदभक्त श्रद्धयान्वित अश्वेधाधीक पुण्यम संाति न संशय रामं दूरवादलश्याम पद्मा क्षंपीतवाश स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नराः रामम् लक्ष्मणपूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुस्थम् करुणार्णवम् गुणनिधिम् विप्रियम् धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथायो नाथा पतये नमः श्रीराम राम रघुनंदन राम श्रीराम राम भरताग्रज राम राम श्रीराम राम कस राम रम

श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर यस्य तम वंदे रघुनंदनम् लोकाभिरामं रणरंगधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणा श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुर्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम, राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखा वन्दे वाल्मीकिकोकिलम् आपदामपहरतारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीराम भू भू नमा हर्जन हव बीजा राम सुखसंपदा तर्जन रामो राजमणि सदा विजयते रामं रमे संभजे रामेणाभिहता निशाचभि रामायतास्मै नमः रामान्नास्ति परायणं परतरम् रामस्य दाशोष्म्य हम रामे चेतलय सदा भवतु मे भो राम मुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् नाम राम, राम नाम वराल राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वराल राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम् वरालमे इति श्रीबुधकौशिकमुनिविरचितम् श्रीरामरक्षास्तोत्रं सम्पूर्णम् अथ श्रीरामरक्षास्तोत्रम् ओम अश्य श्री राम रक्षा स्तोत्र मंत्र बुध कौशिक ऋषि श्री सीता राम चंद्रो देवता अनुष्टुप छंद सीता शक्ति श्रीमान हनुमान की लकम श्री राम चंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोग अथ ध्यानम् ध्याये दाजानुभावुम् धरत्सरधनुसंबद्ध पद्मासनस्थम् पीतम् वासो वसानम् नवकमलतल स्पर्धिनेतम् प्रशनम् वामांकारुध्दशीता मुखकमलमिलोचनम् नीरदाभम् नानालङ्कारदीपं दधकमुरुजटामण्डलं रामचन्द्रम् अथ स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं जीवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटुमण्डितम् सासितूणधनुर्बाणो पाणिं नक्तञ्चरान्तकम् स्वलीलया जगत्रातुर् आविर्भूतमजं विभुम् राम रक्षां पठिता जहों पापघनीम सर्व शिरो मे मेरा घवपातु भालम दशरथात्मजहों कौसल्ये योद्रशोपातु इश्वा मित्र प्रिय हस्ती पातु मखताता मुखम सौमित्र जिह्वाम विद्यानिधि पातु कंठम भरत वंदितः स्कंधौ दिव्यायुधः पातु भुजौ भग्नेश कार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यम पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवे सह कटीपातु शक्थिनी हनुमत्प्रभुः उरु रघुत्तमः पातु, पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृतपातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु, पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् चिरायुः सुखी पुत्री विजयी विनयी भवेत् चारिण भूतलव्योम सद्म चारिणः सद्मचारिणः न द्रष्टुमपि सक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्देति वा स्मरन् नरो न लिप्यते पापेर्भुक्तिम् मुक्तिम् च विन्दति जगज्जैत्रेकमन्त्रेण रामनाम्ना विरक्षितम् यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः वज्रपंजर पञ्जरनामेदं यो राम कवचम् स्मरे अभ्याहताज्ञः सर्वत्र लभते जयमङ्गलं आदिष्टवान यथा स्वप्ने राम रक्षामि मां हरहो तथा लिखितवान् बातः क बुद्ध कौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान्सनः प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापशौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ तायेताम् नो रघूत्तमौ आत वक्षया विशुस्पृशावक्षया शुगनिषङ्गशङ्गिनौ रक्षणाय मम रामलक्ष्मणा वक्रतः पतिशदेव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथान्नः स रामः पातुश लक्ष्मणः रामो दास रथी सूरो लक्ष्मणानुचरो बलि काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रघुतमः वेदांत वेद्यो यज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपन्नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दूर्वादलश्यामम् पद्माक्षम्पीत वाशसम् स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं लघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम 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 श्रीराम राम भरताग्रज राम राम श्रीराम राम रामरणकरकस राम राम श्रीराम राम रामशरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचशादृढमि श्रीरामचन्द्रचरणौ शिर्षानमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखारामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर् नान्यं नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वा नरयूथमुख्यं श्रीरामधूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् आपदामपहरतारम् दातारं सर्वसम्पदां लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहम् हर्जनं हवबीजानां मर्जनं सुखसम्पदाम् तर जनम यमदूताना राम रामेति गर्जनम रामो राजमणि सदा विजयते रामं रमे संभजये रामेणाभिहतान् साचरचम रामायतास्मै नमः रामानास्ति परायणं परतरं रामस्य दाशोऽस्म्यहं रामे चेत्तलयः सदा भवतु मे भो राम मानुज राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानमे राम वरान रामेति रामेति रामे रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरालने राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वराल इति श्रीबुधकौशिकमुनिविरचितम् श्रीरामरक्षास्तोत्रं सम्पू